मन्दस्मितशतकम्। बध्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्छिदे देहिनां कन्दर्पागमतन्त्रमूलगुरवे कल्याणकेलीभुवे कामाक्ष्या घनसारपुञ्जरजसे कामद्रुहश्चक्षुषां मन्दारस्तबकप्रभामदमुषे मन्दस्मितज्योतिषे सध्रीचेनवमल्लिका सुमनसां नासाग्रमुक्तामनेः आचार्याय मृणालकाण्डमहसां नैसर्गिकाय द्विषे स्वर्धुन्या सह युध्वनेः मरुचेः अर्धासनाध्यासिने कामाक्ष्या स्मितमञ्जरीधवलिमाद्वैताय तस्मै नमः। कर्पूरद्युतिचातुरीमतितरामल्पीयसीं कुर्वती दौर्भाग्योदयमेव संविदधती दोषाकरीणां त्विषां क्षुल्लानेव मनोज्ञमल्लिनिकरान् फुल्लानपि व्यञ्जति कामाक्ष्याः मृदुलस्मितांशुलहरी कामप्रसूरस्तु मे। या पीनस्तनमण्डलोपरिलसत्कर्पूरलेपायते या नीलेक्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यधुनीतरङ्गितततिषु व्यालोलहंसायते कामाक्ष्याः शिशिरीकरोतु हृदयं सा मे स्मितप्राचुरी। येषां गच्छति पूर्वपक्षसरणिं कौमुद्वतश्वेतिमा येषां सन्ततमारुरुक्षति तुलाकक्ष्यां शरच्चन्द्रमाः येषामिच्छति कम्बुरप्यसुलभाम् अन्ते वसत्प्रक्रियां कामाक्ष्याः ममतां हरन्तु मम ते हासत्विषामङ्कुराः। आशासीमसु सन्ततं विदधती नैषाकरीं व्याक्रियां काशानामभिमानभङ्गकलना कौशल्यमाबिभ्रती ईशानेन विलोकिता सकुतुकं कामाक्षिते कल्मष क्लेशापायकरी चकास्तिलहरी मन्दस्मितज्योतिषाम्। आरूढस्य समुन्नतस्तनतटे साम्राज्यसिंहासनं कन्दर्पस्य विभोर्जगत्त्रयजयप्राकट्यमुद्रानिधेः यस्याश्चामरचातुरीं कलयते रश्मिच्छटा चञ्चला सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षिते। शम्भोर्या परिरम्भसम्भ्रमविधौ नैर्मल्यसीमानिधिः गैर्वाणीव तरङ्गिनी कृतमृदुस्यन्दां कलिन्दात्मजां कल्माषीकुरुते कलङ्कसुषमां कण्ठस्थले चुम्बिनी कामाक्ष्याः स्मितकन्दली भवतु सा कल्याणसन्दोहिनी। जेतुं हारलतामिव स्तनतटीं सञ्जग्मषी सन्ततं गन्तुं निर्मलतामिव द्विगुणितां मग्ना कृपास्रोतसी लब्धुं विस्मयनीयतामिव हरं रागाकुलं कुर्वती मञ्जुस्ते स्मितमञ्जरी भवभयं मथ्नातु कामाक्षि मे। श्वेतापि प्रकटं निशाकररुचां मालिन्यमातन्वती शीतापि स्मरपावकं पशुपतेः सन्धुक्षयन्ती सदा स्वाभाव्यादधराश्रितापि नमताम् उच्चैर्दिशन्ती गतिं कामाक्षि स्फुटमन्तरा स्फुरतु नस्त्वन्मन्दहासप्रभा। वक्त्रश्रीसरसी जले तरलितभ्रूवल्लिकल्लोलिते कालिं नादधती कटाक्षदनुषा माधुव्रतीं व्यापृतिं
निर्निद्रामलपुण्डरीककुहना पाण्डित्यमाबिभ्रति कामाक्ष्याः स्मितचातुरी मम मनः कातर्यमुन्मूलयेत् नित्यं बाधितबन्धुजीवमधरं मैत्रीजुषं पल्लवैः शुद्धस्य द्विजमण्डलस्य च तिरस्कर्तारमप्याश्रिता या वैमल्यवती सदैव नमतां चेतः पुनीतेतरां कामाक्ष्याः हृदयं प्रसादयतु मे सा मन्दहासप्रभा दृह्यन्ती तमसे मुहुः कुमुदिनी साहाय्यमाबिभ्रति यान्ती चन्द्रकिशोरशेखरवपुः सौधाङ्गने प्रेङ्खनं ज्ञानाम्भोनिधिवीचिकां सुमनसां कूलङ्कषां कुर्वती कामाक्ष्याः स्मितकौमुदी हरतु मे संसारतापोदयम् काश्मीरद्रवधातुकर्दमरुचां कल्माषतां बिभ्रति हंसौघैरिव कुर्वती परिचितं हारीकृतैर्मौक्तिकैः वक्षोजन्मतुषारशैलकटके सञ्चारमातन्वति कामाक्ष्याः मृदुलस्मितद्युतिमयी भागीरथे भासते कम्बोर्वंशपरम्परा इव कृपा सन्तानवल्ली भुवः सम्फुल्लस्तबका इव प्रसृमरामूर्ताः प्रसादा इव वाक्पीयूषकना इव त्रिपदगा पर्यायभेदा इव भ्राजन्ते तव मन्दहासकिरणाः कामाक्षि काञ्चिप्रिये वक्षोजे घनसारपत्ररचना भङ्गी सपत्नायिता कण्ठे बन्धुरदन्तपङ्क्त्रकुहनां व्यापारमुद्रायिता ओष्ठश्रीनिकुरुम्बपल्लवपुटे प्रेङ्खत्प्रसूनायिता कामाक्षी स्फुरतां मदीयहृदये त्वन्मन्दहासप्रभा येषां बिन्दुरिवोपरि प्रचलितो नासाग्रमुक्तामणिः येषां दीन इवाधिकण्ठमयते हारः करालम्बनम् येषां बन्धुरिवोष्ठयोररुणिमा धत्ते स्वयं रञ्जनं कामाक्ष्याः प्रभवन्तु ते मम शिवोल्लासाय हासाङ्कुराः या जाड्याम्बुनिधिं क्षिणोति भजतां वैरायते कैरवेः नित्यं या नियमेन याचयत ते कर्तुं त्रिनेत्रोत्सवं बिम्बं चान्द्रमसं च वञ्चयति या गर्वेण सा तादृशी कामाक्षि स्मितमञ्जरी तव कथं ज्योत्स्नेत्यसौ कीर्त्यते आरूढारभसात्पुररिपोः आश्लेषणोपक्रमे याते मातरुपैति दिव्यतटिनी शङ्काकरी तत्क्षणम् ओष्ठं वेपयति भ्रुवौ कुटिलयति आनम्रयत्याननं तां वन्दे मृदुहासपूरसुषमां कामाक्षि कामप्रदे वक्त्रेन्दोस्तव चन्द्रिका स्मितरुचिर्वल्गुस्फुरन्ती सतां स्याच्चेद्युक्तमिदं चकोरमनसां कामाक्षि कौतूहलम् एतच्चित्रमहर्निशं यदधिकां येषा रुचिं गाहते बिम्बोष्ठद्युमनिप्रभास्वपि च यद्बिम्बोकमालम्बते सादृश्यं कलशाम्बुधेर्वहति ते कामाक्षि मन्दस्मितम् शोभामोष्ठरुचाम्बविद्रुमभवामेतद्भिदां ब्रूमहे एकस्मादुदितं पुरा किल पपौ सद्यः पुराणः पुमान् अद्याप्यन्यसमुद्भवं रसयते
माधुर्यरूपं रसम् उत्तुङ्गस्तनकुम्भशैलकटके विस्तारिकस्तूरिका पत्रश्रीजुषि चञ्चला स्मितरुचः कामाक्षि ते कोमलाः सन्ध्यादीधितिरञ्जिता इव मुहुः सान्द्राधरज्योतिषा या लोलामलशारदाभ्रशकलं व्यापारमातन्वते क्षीरं दूरत एव तिष्ठतु कथं वैमल्यमात्रादिदम् मातस्ते सह पीठवीथिमयतां मन्दस्मितैर्मञ्जुलैः किञ्चेयं तु भिदास्ति दोहनवशात् एकं तु सञ्जायते कामाक्षि स्वयमर्थितं प्रणमतामन्यमेतद्दुदोह्यते कर्पूरैरमृतांशुभिर्जननि ते कान्तैश्च चन्द्रातपैः मुक्ताहारगुणैर्मृणालवलयै मन्दस्मितश्रीरियं श्रीकाञ्चीश्वरि सज्जनैः समतया कामाक्षि संस्तूयते तत्तादृक्ममतापशान्तिविधये किं देवि मन्दायते मध्ये गर्भितमञ्जुवाक्यलहरी माध्वीझरी शीतला मन्दारस्तबकायते जननि ते मन्दस्मितां शुच्छटा यस्या वर्धयितुं मुहुर्विकसनं कामाक्षि कामद्रुहो वल्गुर्वीक्षणविभ्रमव्यतिकरो वासन्तमासायते बिम्बोष्ठद्युतिपुञ्जरञ्जितरुचिस्त्वन्मन्दहासच्छटा कल्याणं गिरिसार्वभौमतनये कल्लोलयत्वाशु मे फुल्लन्मल्लिपिनद्धहलकमयी कामाक्षि मालेवय श्रीकाञ्चीश्वरी मारमर्दितुरुरोर्मध्ये मुहुर्लम्बते बिभ्राणाशरदभ्रविभ्रमदशां विद्योतमानाप्यसौ कामाक्षि स्मितमञ्जरी किरीटिते कारुण्यधारारसम् आश्चर्यं शिशिरीकरोति जगतीम् आलोक्य चैनामहो कामं खेलति नीलकण्ठहृदयं कौतूहलान्दोलितम् प्रेङ्खत्प्रौढकटाक्षकुञ्जकुहरेष्वत्यच्छगुच्छायितं वक्त्रेन्दुच्छविसिन्धुवीचिनिचये फेनप्रतानायिनं नैरन्तर्यविजृम्भितस्तननटे नैचोलपट्टायितं कल्माषं कबलीकरोतु मम ते कामाक्षि मन्दस्मितम् पीयूषं तव मन्थरस्मितमिति व्यर्थैव सापप्रथा कामाक्षि ध्रुवमीदृशं यदि भवेदेतत्कथं वा शिवे मन्दारस्य कथालवं न सहते मथ्नाति मन्दाकिनी इन्दुं निन्दति कीर्तिते च कलशीपाथोऽधिमीर्ष्यायते विश्वेषां नयनोत्सवं वितनुतां विद्योततां चन्द्रमाः विख्यातो मदनान्तकेन मुकुटीमध्ये च सम्मान्यताम् आह किं जातमनेन हाससुषमाम् आलोक्य कामाक्षि ते कालङ्कीमवलम्बते खलु दशां कल्माषहीनोऽप्यसौ चेतः शीतलयन्तु नः पशुपतेः आनन्दजीवातवः नम्राणां नयनाध्वसीमसुशरच्चन्द्रातपोपक्रमाः संसाराख्यसरोरुहाकरखली कारे तुषारोत्कराः कामाक्षि स्मरकीर्तिबीजनिकराः त्वन्मन्दहासाङ्कुराः कर्मौघाख्यतमः कचाकचिकरात् कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवनक्षेमङ्करानङ्कुरान्
ये वक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्भोरुह द्वेषोद्घोषणचातुरीमिव तिरस्कर्तुं परिष्कुर्वते कुर्युर्नः कुलशैलराजतनये कूलङ्कषं मङ्गलम् कुन्दस्पर्धनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः ये कामाक्षि समस्तसाक्षिनयनं सन्तोषयन्तीश्वरं कर्पूरप्रकरा इव प्रसृमराः पुंसामसाधारणाः कम्रेण स्नपयस्व कर्मकुहना चोरेण मारागम व्याख्याशिक्षणदीक्षितेन विदुषामक्षीणलक्ष्मीपुषा कामाक्षिस्मितकन्दलेन कलुष स्फोटत्क्रियाचुञ्चुना कारुण्यामृतवीचिका विहरणा प्राचुर्यधुर्येण माम् त्वन्मन्दस्मितकन्दलस्य नियतं कामाक्षि शङ्कामहे बिम्बः कश्चन नूतनः प्रचलितो नैशाकरः श्रीकरः किं च क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका बिम्बो कोऽपि विडम्बयेव कुहना मल्लीमतल्लीरुचः दुष्कर्मार्गनिसर्गककर्षमः सम्पर्कतप्तं मिलत् पङ्कं शङ्करवल्लभे मम मनः कामाक्षि काञ्चीश्वरी अम्ब त्वन्मृदुलस्मितामृतरसे मङ्क्त्वा विधूयव्यथाम् आनन्दोदयसौधशृङ्गपदवीमारोढुमाकाङ्क्षति नम्राणां नगराजशेखरसुतेनाकालयानां पुरः कामाक्षि त्वरया विपत्प्रशमने कारुण्यधाराः किरन् आगच्छन्तमनुग्रहं प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहास एव तनुते नाथे सुधाशीतलः कामाक्षि प्रथमा न विभ्रमनिधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहास एव गिरिजे मुष्णातु मे किल्बिषम् यं द्रष्टुं विहिते करग्रह उमे शम्भुस्त्रपामीलितं स्मेरं कारयति स्म ताण्डवविनोदानन्दिना तण्डुना क्षुण्णं केनचिदेवधीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः मुग्धैर्द्रष्टुमशक्यमेव मनसा मूढस्य मे चक्षुषः मार्गं दर्शयतु प्रदीपैव ते मन्दस्मितश्रीरियम् ज्योत्स्नाकान्तिभिरेव निर्मलतरं नैशाकरं मण्डलम् हंसैरेव शरद्विकाससमये व्याकोचमम्भोरुहं स्वेच्छैरेव विकस्वरैरुडुगणैः कामाक्षि बिम्बं दिवः पुण्यैरेव मृदुस्मितैस्तव मुखं पुष्णाति शोभाभरम् मानग्रन्थिविधुन्तु देनरभसात् आस्वाद्यमानेन वा प्रेमाडम्बरपूर्णिमाहिमकरे कामाक्षि ते तत्क्षणम् आलोक्यस्मितचन्द्रिकां मुहुरिमाम् उन्मीलनं जग्मुषीं चेतःशीलयते चकोरचरितं चन्द्रार्धचूडामणेः कामाक्षि स्मितमञ्जरीं तव भजे यस्यास्त्विषामङ्कुरान् आपीनस्तनपानलालसतया निःशङ्कमङ्केशयः ऊर्ध्वं वीक्ष्य विकर्षति प्रसृमरान् उद्दामया शुण्डया सूनुस्ते विसशङ्कया शुकुहनादन्तावलग्रामणीः गाढाश्लेषविमर्दसम्भ्रमवशात् उद्दाममुक्ता गुण प्रालम्बे कुचकुम्भयोर्विगलिते दक्षद्विषो वक्षसि
या सख्येन पिनह्यति प्रचुरया भासा तदीयां दशां सा कामाक्षि तवास्य चेतसि कनत्वच्छास्मितां शुच्छटा मन्दारे तव मन्थरस्मितरुचो मात्सर्यमालोक्यते कामाक्षि स्मरशासने च नियतं रागोदयो लक्ष्यते चान्द्रेषु द्युतिमञ्जरेषु च महान् द्वेषाङ्कुरो दृश्यते शुद्धानां कथमीदृशी गिरिसुते शुद्धा दशा कथ्यताम् पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मथ्यते माहेशैश्च जटाकलापनिगडैः मन्दाकिनी नह्यते शीतांशुः परिभूयते च तमसा तस्मादनेतादृशी कामाक्षि स्मितमञ्जरी तव वचो वैदग्ध्यमुल्लङ्घते आशङ्के तव मन्दहासलहरीमन्यादृशीं चन्द्रिकाम् एकां रेशकुटुम्बिनि प्रतिपदं यस्याः प्रभासङ्गमे वक्षोजाम्बुरुहेण ते रहयतः काञ्चीदशां कौट्मलीम् आस्याम्भोरुहमम्बकिं च शनकैः आलम्बते फुल्लताम् आस्तीर्णाधरकान्तिपल्लवचये पातं मुहुर्जग्मुषी कामद्रोहिणी मांसलस्मरशरज्ज्वालावलिं व्यञ्जति निन्दन्ती घनसारहारवलय ज्योत्स्ना मृणालानि ते कामाक्षि स्मितचातुरी विरहिणी रीतिं जगाहेतराम् सूर्यालोकविधौ विकासमधिकं यान्ति हरन्ति तमः सन्दोहं नमतां निजस्मरणतो दोषाकरद्वेषिणी निर्यान्ति वदनारविन्दकुहरान् निर्धूतजाड्यानृणां श्रीकामाक्षि तव स्मितद्युतिमयी चित्रीयते चन्द्रिका कुण्डीकुर्युरमीकुबोधघटनामस्मन्मनोमाथिनीं श्रीकामाक्षि शिवङ्करास्तव शिवे श्रीमन्दहासाङ्कुराः ये तन्वन्ति निरन्तरं तरुणिम स्तम्भेरमग्रामणि कुम्भद्वन्द्वविडम्बिनी स्तनतटे मुक्ताकुथाडम्बरम् प्रेङ्खन्तः शरदम्बुदायिव शनैः प्रेमानिलैः प्रेरिताः मज्जन्तो मदनारिकण्ठसुषमा सिन्धौ मुहुर्मन्थरम् श्रीकामाक्षि तव स्मितांशुनिकराः श्यामायमानश्रियः नीलाम्बोधरनैपुणीं ततयितो निर्निद्रयत्यञ्जसा।